घोड़ों के रथ पर सवार सूर्य भगवान आए आपके द्वार। किरणों से भरे आपका घर संसार, सदा सुखी रहे आपका परिवार। सूर्य देवाय नमो नमः। आप सभी परम भक्तों को जय श्री सीताराम, जय श्री राधे श्याम। प्यारे भक्तों, सूर्य देव इस संसार में प्रकाश के प्रतीक माने जाते हैं। सूर्य देव से ही इस संसार में उजाला होता है और सूर्य भगवान जिस पर अपनी कृपा रखते हैं उसके घर संसार में किसी प्रकार का कोई दोष या दुख प्रवेश नहीं करता। यदि कोई भक्त सूर्य भगवान जी को प्रतिदिन जल अर्पित करता है तो उसके रोग दोष दुख दरिद्र सब नष्ट हो जाते हैं। सूर्य देव भाग्य के विधाता हैं, भाग्य के स्वामी हैं। सूर्य देव जी को प्रसन्न करने के लिए सूर्य देव जी को निरंतर जल देना और उनके मंत्र जाप करना, बस इतना काफी है। परम दिव्य शक्ति पर आज आप भक्तों को सूर्य नारायण जी का प्रार्थना मंत्र बताया जाएगा, लेकिन उस मंत्र का फल लेने के लिए आपको उस मंत्र का जाप कम से कम 108 बार करना है। लेकिन यदि किसी कारणवश आप उस मंत्र का जाप नहीं कर सकते तो आप इसे फोन पर चला दीजिए और श्रवण कीजिए। सूर्य नारायण जी कल्याण करेंगे। सूर्य नारायण जी के इस प्रार्थना मंत्र का हम आपको अर्थ बता देते हैं, क्योंकि हमेशा वंदना अर्थ समझकर पूर्ण माला धैर्य और आस्था के साथ शांत मन के साथ करनी चाहिए, तभी उसका फल मिलता है। जय सूर्य नारायण जी की। इस प्रार्थना मंत्र के द्वारा हम सूर्य नारायण जी के चरणों में प्रार्थना कर रहे हैं कि हे ग्रहों में प्रथम परिगणित अदिति के पुत्र और विश्व की रक्षा करने वाले भगवान सूर्य नारायण जी विषम स्थान जनित मेरी पीड़ा का हरण करें। जय सूर्य देव जी की। आइए भक्तों, हम रोग दोष मुक्त उज्जवल भविष्य की कामना हेतु सूर्य नारायण देव जी के इस प्रार्थना मंत्र का जाप शुरू करें। जय सूर्य देव। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः विषम स्थान संभूतां पीड़ाम दहतु मे रवि। ग्रहाणाम आदिरदित्यो लोक लक्षण कारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्फान सम्भूतां पीडां दहतु मे रविः ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः
विष्णुस्थान सम्भूतां पीडां दहतु मे रवि ग्रहाणाम् आदिरदित्यो लोकलक्षणकारकः विष्णुस्थान सम्भूतां पीडां दहतु मे रवि